श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् 51 सर्गः। तं जाग्रतम् अदम्बेन भ्रातुः अर्थाय लक्ष्मणं गुहः सन्तापसन्तप्तः राघवं वाक्यमब्रवीत्। इयं तात सुखाशय्या त्वदर्थम् उपकल्पिता प्रत्याश्वसिः साधु अस्यां राजपुत्र यथा सुखम् उचितो अयं जनः सर्वः क्लेशानां त्वं सुख उचितः गुप्त्यर्थं जागरिष्यामः काकुस्तस्य वयं निशां न हि रामात् प्रियतमः मम आस्ते भुवि कश्चन ब्रवीमि एव च ते सत्यं सत्येन एव च ते शपे अस्य प्रसादात् आशंसे लोके अस्मिन् सुमहत् यशः धर्म अवाप्तिं च विपुलाम् अर्थकामौ च पुष्कलौ सो अहं प्रियसखं रामं शयानं सह सीतया रक्षिष्यामि धनुष्पाणिः सर्वथा ज्ञातिभिः सह न मे अस्ति अविदितं किंचित वने अस्मिन् शर्तः सदा चतुरङ्गं हि अतिबलं सुमहत् सन्तरे मही लक्ष्मणस्तु तदा उवाच रक्ष्यमाणः त्वया अनग न अत्र भीता वयं सर्वे धर्ममेव अनुपश्यता कथं दाशरथौ भूमौ शयाने सह सीतया शक्या निद्रा मया लब्धुं जीवितं वा सुखानि वा यो न देवासुरैः सर्वैः शक्यः प्रसहितुं युधि तं पश्य सुखसंसुप्तं तृणेषु सह सीतया यो मन्त्रतपसा लब्धः विविधैश्च पराक्रमैः एकः दशरथस्य एष पुत्रः सदृशलक्षणः अस्मिन् प्रव्रजिते राजा न चिरं वर्तयिष्यति विधवा मेदिनी नूनं क्षिप्रमेव भविष्यति विनद्य सुमहानादं श्रमेण उपरताः स्त्रियः निर्घोष उपरतं तात मन्ये राजनिवेशनं कौसल्या चैव राजा च तथैव जननी मम न आशंसे यदि जीवन्ति सर्वे ते शर्वरीम् इमां जीवेदपि हि मे माता शत्रुघ्नस्य अन्ववेक्षया तद् दुःखं यदि कौसल्या वीरसूः विनशिष्यति अनुरक्तजनाकीर्णा सुखालोकप्रियावः राजव्यसन संसृष्टा सा पुरी विनशिष्यति कथं पुत्रं महात्मानं ज्येष्ठपुत्रम् अपश्यतः शरीरं धारयिष्यन्ति प्राणाः राज्ञः महात्मनः विनष्टे नृपतौ पश्चात् कौसल्या विनशिष्यति अनन्तरं च मातापि मम नाशम् उपैष्यति अतिक्रान्तम् अनवाप्य मनोरथं राज्ये रामम् अनिक्षिप्य पिता मे विनशिष्यति सिद्धार्थाः पितरं वृत्तं तस्मिन् काले हि उपस्थिते प्रेतकार्येषु सर्वेषु संकरिष्यन्ति राघवं रम्य चत्वरसंस्थानं संविभक्तमहापतां हर्म्य प्रासादसम्पन्नां गणिका वरशोभितां रथ अश्वगज संवादां तूर्यनाद निनादितां सर्वकल्याणसम्पूर्णां हृष्टपृष्ठजनाकुलाम् आराम उद्यान संपन्नां समाज उत्सव लक्ष्यशालिनीं सुखिता विचरिष्यन्ति राजधानीं पितुर्मम अपि जीवे दशरथः वनवासात् पुनर्वयं प्रत्यागम्य महात्मानम् अपि पश्याम सुव्रतम् अपि सत्यप्रतिज्ञेन सार्धं कुशलिना वयं निवृत्ते वनवासे अस्मिन् अयोध्यां प्रविशेमहि परिदेवयमानस्य दुःखार्तस्य महात्मनः तिष्ठतः राजपुत्रस्य शर्वरी सा अत्यवर्तत तथा हि सत्यं ब्रुवति प्रजाहिते नरेन्द्रसूनौ गुरुसौहृदात् गुहः मुमोच बाष्पं व्यसन अभिपीडितः ज्वरातुरः नागैव व्यथातुरः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 51 सर्गः। सीतारामाभ्यां नमः। सर्गः प्रभातायां तु शर्वर्यां पृथुवक्षा महायशाः उवाच रामः सौमित्रिं लक्ष्मणं शुभलक्षणं भास्कर उदयकालो असौ गता भगवती निशा असौ कृष्णः विहगः कोकिलः तात कूजति बर्हिणानां च निर्घोषः श्रूयते नदतां वने तराम जाह्नवीं सौम्य शीघ्रगां सागरङ्गमां विज्ञाय रामस्य वचः सौमित्रिः मित्रनन्दनः गुहाम् आमन्त्र्य सूतं च सो अतितिष्ठत् भ्रातुरग्रतः स तु रामस्य वचनं निशम्य प्रतिगृह्य च स्थपतिः तूर्णम् आहूय सचिवान् इदमब्रवीत् अस्य वाहनसंयुक्तां कर्णग्राहवतीं शुभां सुप्रथारां
दृढां तीर्थे शीघ्रं नावम् उपाहर तं निशम्य गुह आदेशं गुह अमात्यः गतः महान् उपोह्य रुचिरां नावं गुहाय प्रत्यवेदयत् ततः स प्राञ्जलिः भूत्वा गुहः राघवम् अब्रवीत् उपस्थिता इयं नौः देव भूयः किं करवाणि ते तव अमरसुतप्रख्य तर्तुं सागरगामिनीं नौः इयं पुरुषव्याघ्र शीघ्रमारोह सुव्रत अत उवाच महातेजा रामः गुहमिदं वचः कृतकामो अस्मि भवता शीघ्रम् आरोपयताम् इति ततः कल्पान् सन्नह्य खड्गौ बद्ध्वा च धन्विनौ जग्मतुः येन तां गङ्गां सीतया सह राघवौ राममेवं तु धर्मज्ञम् उपागत्य विनीतवत् किमहं करवाणि इति सूतः प्राञ्जलिः अब्रवीत् ततो अब्रवीदाशरथिः सुमन्त्रं स्पृशन् करेण उत्तमदक्षिणेन सुमन्त्र शीघ्रं पुनरेव याहि राज्ञः सकाशे भव च अप्रमत्तः निर्वृतस्व इति उवाच येनम् एतावद्धि कृतं मम रथं विहाय पद्भ्यां तु गमिष्यामः महावनम् आत्मानं तु अभ्यनिज्ञातम् अवेक्ष्य आर्तः सारथिः सुमन्त्रः पुरुषव्याघ्रम् ऐक्ष्वाकम् इदमब्रवीत् न अतिक्रान्तम् इदं लोके पुरुषेण इह केनचित् तव भ्रातृभार्यस्य वासः प्राकृतवत्वने न मन्ये ब्रह्मचर्यं वासु अधीते वा फलोदयः मार्दव आर्जवयोः वापि त्वां चेद् व्यसनमागतं सह राघव वैदेह्या भ्रात्रा चैव वने वसन् त्वं गतिं प्राप्स्यसे वीर त्रिलोकांस्तु जयन्निव वयं खलु हता राम ये त्वया हि अपवञ्चिताः कैकेय्या वेषमेष्यामः पापायाः दुःखभागिनः इति ब्रुवन् आत्मसमं सुमन्त्रः सारथिः तदा दृष्ट्वा दूरगतं रामं दुःखार्थः रुरुदेच्छिरं ततस्तु विगते बाष्पे सूतं स्पृष्ट्वा उदकं शुचिं रामस्तु मधुरं वाक्यं पुनः पुनः उवाच तम् इक्ष्वाकूनां त्वया तुल्यं सुहृदं न लक्ष्ये यथा दशरथः राजा मां न शोचेत् तथा कुरु शोकोपहतचेताश्च वृद्धश्च जगतीपतिः कामभारावसन्नश्च तस्मात् एतद्ब्रवीमि ते यथा ज्ञापयेत् किञ्चित् स महात्मा महीपतिः कैकेय्याः प्रियकामार्थं कार्यं तद् अविकाङ्क्षया एतदर्थं हि राज्यानि प्रशासति नराधिपाः यदेषां सर्वकृत्येषु मनो न प्रतिहन्यते यद्यथा स महाराजः न अलीकम् अधिगच्छति न च तां यदि शोकेन सुमन्त्र कुरुतत्तथा अदृष्टदुःखं राजानं वृद्धम् आर्यं जितेन्द्रियं ब्रूयाः त्वम् अभिवाद्य एव मम हतः इदं वचः मम हेतोः इदं वचः न च अहं अनुशोचामि लक्ष्मणः न च शोचति अयोध्यायाश्च्युताश्च इति वने वत्स्यामहे महेति वा 14 वर्षेषु निवृत्तेषु पुनः पुनः लक्ष्मणं मां सीतां च द्रक्ष्यसे शीघ्रमागतान् एवमुक्त्वा तु राजानं मातरं च सुमन्त्र मे अन्याश्च देवीः सहिताः कैकेयीं च पुनः पुनः आरोग्यं ब्रूहि कौसल्याम् अथ पादाभिवन्दनं सीताया मम च आर्यस्य वचनात् लक्ष्मणस्य च ब्रूयाश्चापि महाराजं भरतं क्षिप्रमाणय आगतश्चापि भरतः स्थाप्यः नृपमते पदे भरतं च परिष्वज्य यौवराज्ये अभिषिच्य च अस्मत् संतापजं दुःखं न त्वाम् अभिभविष्यति भरतश्चापि वक्तव्यः यथा रजनी वर्तसे तथा मातृषु वर्तेत सर्वासु एव अविशेषतः यथा च तव कैकेयी सुमित्रा च अविशेषतः तथैव देवी कौसल्या मम माता विशेषतः यथा च तव कैकेयी सुमित्रा च विशेषतः तथैव देवी कौसल्या मम माता विशेषतः तातस्य प्रियकामेन यौवराज्यमवेक्षत लोकयोः उभयोः शक्यं नित्यदा सुखमेदितुं निवर्त्यमानः रामेण सुमन्त्रः प्रतिबोधितः तत्सर्वं वचनं श्रुत्वा स्नेहात् काकुस्थम् अब्रवीत् यदहं न उपचारेण ब्रूयां स्नेहात् अविक्लवं भक्तिमान् इति तावद् वाक्यं त्वं शन्तुमर्हसि कथं हि त्वद्विहीनो अहं
प्रतियास्यामि तां पुरीं तव तात वियोगेन पुत्रशोकातुरामिव स रामम् अपि तावन्मे रथं दृष्ट्वा तदा जनः विना रामं रथं दृष्ट्वा विदीर्येत अपि सा पुरी दैन्यं हि नगरी गच्छेत् दृष्ट्वा शून्यम् इमं रथं सूत अवशेषं स्वं सैन्यं हत वीरम् इव आहवे दूरे अपि निवसन्तं त्वां मानसेन अग्रतः स्थितं चिन्तयन्तः अद्य नूनं त्वां निराहाराः कृताः प्रजाः दृष्टं तद्वैव त्वया राम यादृशं त्वत्प्रवासने प्रजानां सङ्कुलं वृत्तं त्वच्छोक क्लान्तचेतसाम् आर्तनादः हि यः पौरैः उन्मुक्तः तत्प्रवासने स रथं मां निशाम्य एव कुर्युः शतगुणं ततः अहं किं चापि वक्ष्यामि देवीं तव सुतो मया नीतः असौ मातुलकुलं सन्तापं मा कृता इति असत्यमपि नैव अहं ब्रूयां वचनमीदृशं कथम् अप्रियमेव अहं ब्रूयां सत्यमिदं वचः मम तावत् नियोगस्ताः त्वद्बन्धुजनवाहिनः कथं रथं त्वया हीनं प्रवाह्यन्ति हयोत्तमाः तन्न रक्ष्यामि अहं गन्तुम् अयोध्यां शक्ष्यामि अहं गन्तुम् अयोध्यां त्वदृते अनघ वनवास अनुयानाय माम् अनुज्ञातुमर्हसि यदि मे याचमानस्य त्यागमेव करिष्यसि स रथः अग्निं प्रवेक्ष्यामि त्यक्तमात्रैः त्वया भविष्यन्ति वने यानि तपो विघ्नकराणि ते रथेन बाधिष्ये तानि सर्वाणि राघव त्वत्कृतेन मया प्राप्तं रथचर्या कृतं सुखम् आशंसे त्वत्कृतेन अहं वनवासकृतं सुखं प्रसीद इच्छामि ते अरण्ये भवितुं प्रत्यनन्तरः प्रीत्या अभिहितम् ऐच्छामि भव मे प्रयत्नतरः इमे अपि च हया वीर यदि ते वनवासिनः परिचर्यां करिष्यन्ति प्राप्स्यन्ति परमां गतिं तव शुश्रूषणं मूर्ध्ना करिष्यामि वने वसन् अयोध्यां देवलोकं वा सर्वथा प्रजहामि अहं न हि शक्या प्रवेष्टुं सा मया अयोध्या त्वया विना राजधानी महेन्द्रस्य यथा दुष्कृतकर्मणा वनवासे चयं प्राप्ते मम एष हि मनोरथः यद् अनेन रथेन एव त्वां वहेयं पुरीं पुनः 14 हि वर्षाणि सहितस्य त्वया वने क्षणभूतानि यास्यन्ति शतसङ्ख्यानि च अन्यथा वरभृत्यवत्सल तिष्ठन्तं पुत्रगते पथि भक्तं भृत्यं स्थितं स्थित्वा न मां त्वं हातुमर्हसि एवं बहुविधं दीनं याचमानं पुनः पुनः रामः भृत्य अनुकम्पितो सुमन्त्रमिदमब्रवीत् जानामि परमां भक्तिम् अहं ते भर्तृवत्सल शृणु चापि यदर्थं त्वां प्रेषयामि पुरीमितः नगरीं त्वां गतं दृष्ट्वा जननी मे यबीयसि कैकेयी प्रत्ययं गच्छेत् इति रामः वनं गतः विपरीते तुष्टिहीना वनवासं गते मयि राजानं न अतिशङ्केत मिथ्यावादी इति धार्मिकम् एष मे प्रथमकल्पः यदम्बा मे यवीयसि भरत आरक्षितं स्वीतं पुत्रराज्यमवाप्स्यते मम प्रियार्थं राज्ञश्च सुमन्त्र त्वं पुरीं व्रज सन्दिष्ट चापि यान् अर्थान् स्थान् ब्रूयाः तथा इत्युक्त्वा वचनं सूतं सान्त्वयित्वा पुनः पुनः गुहं वचनम् अक्लीबः रामः हेतुमत् अब्रवीत् न इदानीं गुह योग्यो अयं वासः मे सजने वने अवश्यम् आश्रमे वासः कर्तव्यः तद्गतः विधिः सोऽहं गृहीत्वा नियमं तपस्वी जनभूषणं हितकामः पितुः भूयः सीताया लक्ष्मणस्य च जटाः कृत्वा गमिष्यामि न्यग्रोदक्षीरम् आनय तत्क्षीरं राजपुत्राय गुहः क्षिप्रम् उपाहरत् लक्ष्मणस्य आत्मनश्चैव रामः तेन अकरोत् जटाः दीर्घबाहुः नरव्याघ्रः जटिलत्वम् अधारयत् तौ तथा चीरसम्पन्नौ जटामण्डलधारिणौ अशोभतां ऋषिसमौ भ्रातरौ रामलक्ष्मणौ ततो वैखानसं आस्थितः सः लक्ष्मणः व्रतम् आदिष्टवान् रामः सः अयं गुहम् अब्रवीत् अप्रमत्तः बले कोशे दुर्गे जनपदे तथा भवेता गुह राज्यं हि दूर आरक्षतमं मथम्
ततस्तं अनुज्ञाप्य गुहम् इक्ष्वाकुनन्दनः जगामतूर्णमव्यग्रः स भार्यः सह लक्ष्मणः स तु दृष्ट्वा नदीतीरे नावम् इक्ष्वाकुनन्दनः तितिषुः शीघ्रगां गङ्गाम् इदं वचनमब्रवीत् आरोह त्वं नरव्याघ्र स्थितां नावमिमं शनैः सीतां चापि आरोपय अन्वक्षं परिगृह्य मनस्विनीं स भ्रातुः शासनं श्रुत्वा सर्वम् अप्रतिकूलयन् आरोप्य मैथिलीं पूर्वम् आरुरोह आत्मवान् ततः अथ आरुरोह तेजस्वी स्वयं लक्ष्मणपूर्वजः ततो निषाद अधिपतिः गुहः ज्ञातीन् अचोदयत् राघवो अपि महातेजा नावमारुह्य तां ततः ब्रह्मवच्छत्रवच्चैव जजाप हितमात्मनः आचम्य च यथाशास्त्रं नदीं तां सह सीतया प्रणमत् प्रीतिसन्तुष्टः लक्ष्मणश्च महारथः अनुज्ञाय सुमन्त्रं च सबलं चैव तं गुहम् आस्थाय नावं रामः तु चोदयामास नाविकान् ततस्तैः चालिता नौका कर्णधारसमाहिता शुभस्पय वेग अभिगता शीघ्रं सलिलम् अत्यगात् मद्यं तु समनुप्राप्य भगीरथ्याः तु अनिन्दिता वैदेही प्राञ्जलिर्भूत्वा तां नदीमिदमब्रवीत् पुत्रो दशरथस्य अयं महाराजस्य धीमतः निदेशं पालयतु येनं गङ्गे त्वद् अभिरक्षितः 14 वर्षाणि समग्राणि उष्यकानने भ्रात्रा सह मया चैव पुनः प्रत्यागमिष्यति ततस्त्वां देवी सुभगे क्षेमेण पुनरागता यक्षे प्रमुदिता गङ्गे सर्वकामसमृद्धिनी त्वं हि त्रिपदगा देवी ब्रह्मलोकं समक्षसे भार्या च उदधिराज्यस्य लोके अस्मिन् सम्प्रदृश्यसे सा त्वां देवी नमस्यामि प्रशंसामि च शोभने प्राप्तराज्ये नरव्याघ्रे शिवेन पुनरागते गवां 100,000 च वस्त्राणि अन्नं च पेशलं ब्राह्मणेभ्यः प्रदास्यामि तव प्रियचिकीर्षया सुराघटसहस्रेण मांसभूतौ ओदनेन च यक्षे त्वां प्रियतां देवी पुरीं पुनरुपागता यानि त्वत्तीरवासीनि दैवतानि च सन्ति तानि सर्वाणि यच्छामि तीर्थानि आयतनानि च पुनरेव महाबाहुः मया भ्रात्रा च सङ्गतः अयोध्या वनवासात् प्रविशन्तु अनगः अनगे तथा सम्भाषमाणा सा सीता गङ्गामनिन्दिता दक्षिणं तीरं क्षिप्रमेव अभ्युपागमत् तीरं तु समनुप्राप्य नावं हित्वा ररषभः प्रातिष्ठत सह भ्रात्रा दैदेह्या च परन्तपः अथ अब्रवीत् महाबाहुः सुमित्रानन्दवर्धनं भव संरक्षणार्थाय सजने विजनेऽपि वा अवश्यं रक्षणं कार्यं मद्विदैः विजने वने अग्रतः गच्छ सौमित्रे सीता त्वामनुगच्छतु पृष्ठतः अनुगमिष्यामि सीतां त्वां च अनुपालयन् अन्योन्यस्य हि नः रक्षा कर्तव्या पुरुषर्षभ न हि तावदधिक्रान्ता असुकरा काचन क्रिया अद्य दुःखं तु वैदेही वनवासस्य वेत्स्यति प्रणष्ट जनसम्पादं क्षेत्र आराम विवर्जितं विषमं च प्राप्तं च वनं मध्य प्रवेक्ष्यति श्रुत्वा रामस्य वचनं प्रतस्ते लक्ष्मण अग्रतः अनन्तरं तु सीताया राघवः रघुनन्दनः गतं तु गङ्गा पारमाशु रामं सुमन्त्रः सततं निरीच्य अद्वप्रकर्षाद् विनिवृत्तदृष्टिः मुमोच बाष्पं व्यतितः तपस्वी स लोकपाल प्रतिमप्रभावः तीर्त्वा महात्मा वरदः महान् नदीं ततः समृद्धान् शुभसस्यमालिनः क्रमेण वत्सान् मुदितान् उपागमत् तौ तत्र हत्वाश्चतुरः महामृगान् वराहं ऋष्यं पृषतं महारुरुम् आदाय मेद्यं त्वरितं बुभुक्षितौ वासाय काले ययितुः वनस्पतिम् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 53 सर्गः सीतारामाभ्यां नमः 53 सर्गः स तं वृक्षं समासाद्य सन्ध्याम् अन्वास्य पश्चिमां रामः रमयतां श्रेष्ठः इति होवाच लक्ष्मणम् अद्य इयं
प्रथमा रात्रिः याता जनपदात् बहिः या सुमन्त्रेण रहिता तां न उत्कण्ठितुम् अर्हसि जागर्तव्यम् अतन्त्रिभ्याम् अद्य प्रभृतिरात्रिषु योगक्षेमौ हि सीताया वर्तेथ लक्ष्मण आवयोः रात्रिं कथञ्चित् एव इमां सौमित्रे वर्तयामहे अपवर्तामहे भूमौ आस्तीर्य स्वयम् अर्जितैः स तु संविश्य मेदिन्या महार्घशयन उचितः इमाः सौमित्रये रामः व्याजहार कथाः शुभाः ध्रुवं मध्य महाराजः दुःखं सोपिति लक्ष्मण कृतकामा तु कैकेयी तुष्टा भवितुमर्हति सा हि देवी महाराजं कैकेयी राजकारणात् अपि न च्छावयेत् प्राणान् दृष्टान् भरतं दृष्ट्वा भरतमागतम् अनाथश्च हि वृद्धश्च मया चैव विना कृतः किं करिष्यति कामात्मा कैकेय्या वशमागतः इदं व्यसनमालोक्य राज्ञश्च मति विभ्रमं काम एव अर्थधर्माभ्यां घरीयान् इति मे मतिः को हि अविद्वानपि पुमान् प्रमदायाः कृते त्यजेत् चन्दानुवर्तिनं पुत्रं तातः मामिव लक्ष्मण सुखीबत सुभार्यश्च भरतः केकयी सुतः मुदितान् कौसलान् एकः यो बोक्ष्यति अधिराजवत् स हि राज्यस्य सर्वस्य सुखमेकं भविष्यति ताते तु वयसा अतीते मयि च अरण्यमाश्रिते अर्थधर्मो परित्यज्य यः कामम् अनुवर्तते एवम् आपद्यते क्षिप्रं राजा दशरथो यथा मन्ये दशरथ अन्ताय मम प्रव्राजनाय च कैकेयी सौम्य सम्प्राप्ता राज्याय भरतस्य च अपि इदानीं तु कैकेयी सौभाग्य मदमोहिता कौसल्यां च सुमित्रां च सा प्रबादेत मत्कृते माता अस्मत्कारणात् देवी सुमित्रा दुःखम् आवसेत् अयोध्याम् इतः एव त्वं काले प्रविश लक्ष्मण अहम् एकः गमिष्यामि सीतया सह दण्डकान् अनाथाया हि नाथः त्वं कौसल्याया भविष्यसि क्षुद्रकर्मा हि कैकेयी द्वेषात् अन्यायम् आचरेत् परिदत्यात् हि धर्मज्ञ गरं ते मम मातरं नूनं जात्यन्तरे तात श्रियः पुत्रैः वियोजिताः जनन्या मम सौमित्रे तद्वत् एतत् उपस्थितं मया हि चिरपृष्ठेन दुःखसंवर्धितेन च विप्रयुज्यत कौसल्या फलकाले दिगस्तु मां सीमन्तिनी काचित् जनयेत् पुत्रीमीदृशं सौमित्रे यो अहमम्बायाः दद्मि शोकम् अनन्तकं मन्ये प्रीतिविशिष्टा सा मत्तः लक्ष्मणं सारिका यत्तस्याः श्रूयते वाक्यं शुकपादम् अरेः दश शोचन्त्याश्च च अल्पभाग्यायाः न किञ्चित् उपकुर्वता पुत्रेण किम् अपुत्रायाः मया कार्यम् अरिन्दम अल्पभाग्या हि मे माता कौसल्या रहिता मया शेते परमदुःखार्ता पतिता शोकसागरे एकः हि अहम् अयोध्यां च पृथिवीं चापि लक्ष्मण तरेयं ऋषिभिः क्रुद्धः ननु वीर्यम् अकारणम् तरेयम् ईशुभिः क्रुद्धः ननु वीर्यम् अकारणम् अधर्मभयभीतश्च परलोकस्य च अनग तेन लक्ष्मणेन अद्य अहम् आत्मानम् अभिषेचये एतदन्यच्च करुणं विलप्य विजने बहु अश्रुपूर्णमुखः दीनः निशीतोष्णीम् उपाविशत् विलाप उपरतं रामं गत अर्चिषम् इव अनलं समुद्रम् इव निर्वेगम् आश्वासयत लक्ष्मणः ध्रुवं मध्यपुरी राम अयोध्या आयुधिनां वर निष्प्रभा त्वयि निष्क्रान्ते गतचन्द्रेव शर्वरी न एतदौपैकं राम यदिदं परितप्यसे विषादयसि सीतां च मां चैव पुरुषर्षभ न च सीता त्वया हीना न च अहमपि राघव मुहूर्तमपि जीवावह जलान्मत्स्यौ इव उद्धृतौ न हि तातं न शत्रुघ्नं न सुमित्रां परन्तप द्रष्टुमिच्छेयम् अद्य अहं स्वर्गं चापि त्वया विना ततः तरत्र समासीनौ न अतिदूरे निरीक्षतां न्यग्रोधे सुकृतां शय्यां भेजाते धर्मवत्सलौ
स लक्ष्मणस्य उत्तमपुष्कलं वचः निशम्य च एवं वनवासम् आदरात् समाः समस्ता विददे परन्तपः प्रपत्य धर्मं सुचिराय राघवः ततस्तु तस्मिन् विजने महाबलौ महावने राघववंशवर्धनौ न तौ भयं सम्भ्रमम् अभ्यपेयतुः यथा एव सिंहौ गिरिसानुगोचरौ। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 53 सर्गः। सीतारामाभ्यां नमः। 54 सर्गः। ते तु तस्मिन् महावृक्षे उषित्वा रजनीं शुभां विमले अभ्युदिते सूर्ये तस्माद्देशात् प्रतस्थिरे यत्र भागीरथीं गङ्गां यमुना अभिप्रवर्तते जग्मुः तं देशम् उद्दिश्य विगाह्य सुमहत्मनं ते भूमिभागान् विविधान् देशांश्चापि मनोहरान् अदृष्टपूर्वान् पश्यन्तः तत्र तत्र यशस्विनः यथा क्षेमेन सम्पश्यन् पुष्पितान् विविधान् द्रुमान् निर्वृत्तमात्रे दिवसे रामः सौमित्रिम् अब्रवीत् प्रयागम् अभितः पश्य सौमित्रे धूमम् उत्तमम् अग्रे भगवतः केतुं मन्ये सन्निहितः मुनिः नूनं प्राप्तास्म संवेदं गंगा यमुनयोः वयं तथा हि श्रूयते शब्दः वारिणः वारिगर्षजः दारूणि प्रभिन्नानि वनजैः उपजीविभिः चिन्नाश्च अपि आश्रमे च एते दृश्यन्ते विविधा द्रुमाः धन्विनौ तौ सुखं गत्वा लम्बमानौ दिवाकरे गङ्गाय मुनयः सन्दौ प्रापतुः निलयं मुनेः रामस्तु आश्रममासाद्य त्रासयन् मृगपक्षिणः गत्वा मुहूर्तम् अध्वानं भरद्वाजम् उपागमत् ततस्तु आश्रममासाद्य मुनेः दर्शनकाङ्क्षिणौ सीतायाम् अनुगतौ वीरौ दूरादेव अवतस्तुः स प्रविश्य महात्मानं ऋषिं शिष्यगणैः वृतं संशितव्रतम् एकाग्रं तपसा लब्धचक्षुषं हुत अग्निहोत्रं दृष्ट्वा एव महाभागः कृताञ्जलिः रामः सौमित्रिणा सार्धं सीतया च अभ्यवादयत् निवेदयत च आत्मानं तस्मै लक्ष्मणपूर्वजः पुत्रो दशरथस्य आवां भगवन् बलरामलक्ष्मणौ भार्या मम इयं कल्याणी वैदेही जनकात्मजा मां च अनुयाता विजनं तपोवनम् अनिन्दिता पित्रा प्रव्राज्यमानं मां सौमित्रिः तु अनुजः प्रियः अयम् अन्वगमत् भ्राता वनमेव धृतव्रतः पित्रा नियुक्ता भगवन् प्रेक्षयामः तपोवनं धर्ममेव आचरिष्यामः तत्र मूलफल अशनाः तस्य तद्वचनं श्रुत्वा राजपुत्रस्य धीमतः उपानयत धर्मात्मा घाम् अर्घ्यम् उदकं ततः नानाविधान् अन्नरसान् वन्यमूलफल आश्रयान् तेभ्यः ददौ तपाः वासं चैव अभ्यकल्पयत् मृगपक्षिभिः आसीनः मुनिभिश्च समन्ततः रामम् आगतम् अभ्यर्च्य स्वागतेन आगतं मुनिः प्रतिगृह्य तु ताम् अर्चाम् उपविष्टं स राघवं भरद्वाजः अब्रवीत् वाक्यं धर्मयुक्तं इदं तदा चिरस्य खलु काकुस्थ पश्यामि अहम् उपागतं श्रुतं तव मया चैव विवासनम् अकारणम् अवकाशः विविक्तः अयं महानद्यः समागमे पुण्यश्च रमणीयश्च वसतु इह भवान् सुखम् एवमुक्तस्तु वचनं भरद्वाजेन राघवः प्रत्युवाच शुभं वाक्यं रामः सर्वहिते रतः भगवन् इत आसन्नः पौरजानपदः जनः सुदर्शम् इह मां प्रेक्ष्य मन्ये अहमिमम् आश्रमम् आगमिष्यति वैदेही मां चापि प्रेक्षकः जनः अनेन कारणेन अहम् इह वासं न रोचये एकान्ते पश्य भगवन् आश्रमस्थानम् उत्तमं रमते यत्र वैदेही सुखार्हा जनकात्मजा एतत् श्रुत्वा शुभं वाक्यं भरद्वाजः महामुनिः राघवस्य तु तद्वाक्यम् अर्थग्राहकम् अब्रवीत् देशक्रोश इतः तात गिरिः यस्मिन् निवत्स्यसि सः ऋषिसेवितः पुण्यपर्वतः शुभदर्शनः गोलाङ्गूलानुचरितः वानरऋक्षनिषेवितः चित्रकूट इति ख्यातः गन्धमादनसन्निभः यावता चित्रकूटस्य नरः शृङ्गाणि अवेक्षते
अवेक्षते कल्याणानि समादत्ते न पापे कुरुते मनः ऋषयः तत्र बहवः विहृत्य शरदां शतं तपसा दिवमारूढाः कपालशिरसा सह प्रविविक्तम् अहं मन्ये तं वासं भवतः सुखम् इह वा वनवासाय वस राम मया सह स रामं सर्वकामैः तं भरद्वाजः प्रिय अतिथिं सभार्यं सह च भ्रात्रा प्रतिजग्राह हर्षयन् तस्य प्रयागे रामस्य तं महर्षिम् उपेयुषः प्रपन्ना रजनी पुण्या चित्राः कथयतः कथाः सीता तृतीयः काकुत्स्थः परिश्रान्तः सुख उचितः भरद्वाज आश्रमे रम्ये तां रात्रिम् अवसत् सुखं प्रभातायां तु स शर्वर्यां भरद्वाजमुपागमथ उवाच नरशार्दूलः मुनिं ज्वलिततेजसं शर्वरीं भगवन् अद्य सत्यशील तव आश्रमे उषिताः स्मः अहः वसितुम् अनुजानातु नः भवान् रात्र्यां तु तस्यां विविष्टायां भरद्वाजः अब्रवीत् इदं मधुमूलफलोपेतं चित्रकूटं व्रज इतिह वासम् औपैकं मन्ये तव राम महाबल नाना नगगण उपेतः किन्नर उरगसेवितः मयूरनादाभिस्तः गजराजनिषेवितः गम्यतां भवता शैलचित्रकूटः सविश्रुतः पुण्यश्च रमणीयश्च बहुमूलफलायुतः तत्र कुञ्जरयूथानि मृगयूथानि चैव हि विचरन्ति वनान्तेषु तानि द्रक्ष्यसि राघव सरित्प्रस्रवणप्रस्थान् दरी कन्दरनिर्जरान् चरतः सीतया सार्धं नन्दयिष्यति मनस्तव प्रहृष्टकोयष्टिब कोकिलस्वनैः विनोदयन्तं च सुखं परं शिवं मृगैश्च मत्तैः बहुभिश्च कुञ्जरैः सुरम्यमासाद्य सम आवास आश्रयम् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 54 सर्गः सीतारामाभ्यां नमः। 55 सर्गः उषित्वा रजनीं तत्र राजपुत्रौ अरिन्दमौ महर्षिम् अभिवाद्य अथ जग्मतुः तं गिरिं प्रति तेषां स्वस्ति अयनं चैव महर्षिः स चकारः प्रस्थितान् प्रेक्ष्य तांश्चैव पिता पुत्रनिव उरसान् ततः प्रचक्रमे वक्तुं वचनं स महामुनिः भरद्वाजः महातेजा रामं सत्यपराक्रमं गङ्गायमनयोः सन्धिम् आसाद्य मनुजऋषभौ काळिन्दीमनुगच्छेतां नदीं पश्चात्मुख आश्रिताम् अथ आसाद्य तु काळिन्दीं प्रतिस्रोतः समागतां तस्याः तीर्थं प्रचरितं प्रकामं प्रेक्ष्य राघव तत्र यूयं प्लवं कृत्वा तरत अंशुमतीं नदीं ततो न्यग्रोधमासाद्य महान्तं हरितच्छदं परीतं बहुभिः वृक्षैः श्यामं सिद्ध उपसेवितं तस्मिन् सीताञ्जलिं कृत्वा प्रयुञ्जीत आशिषां क्रियां समासाद्य च तं वृक्षं वसेद वा अतिक्रमेत वा क्रोशमात्रं ततो गत्वा नीलं प्रेक्ष्य च काननं सल्लकी बदरी मिश्रं रम्यं वंशैश्च यामुनैः स पन्थाः चित्रकूटस्य गतस्य बहुशः मया रम्यः मार्दवयुक्तश्च दावैश्च एव विवर्जितः इति पन्थानमादिश्य महर्षिः संन्यवर्तत अभिवाद्य तथा इति उक्त्वा रामेण विनिवर्तितः उपावृत्ते मुनौ तस्मिन् रामः लक्ष्मणमब्रवीत् कृतपुण्याः स्म भद्रं ते मुनिः यन्नः अनुकम्पते इति तौ पुरुषव्याघ्रौ मन्त्रयित्वा मनस्विनौ सीतामेव अग्रतः कृत्वा काळिन्दीं जग्मतुः नदीम् अथ आसाद्य तु काळिन्दीं शीघ्रस्रोतस्विनीं नदीं चिन्तामापेदिरे सद्यः नदी जलतितीशवः तौ काष्ठसङ्गाठम् अथ चक्रतुः सुमहाप्लवं शुष्कैः वंशैः समाकीर्णम् उशीरैश्च समावृतं ततो वैतसशाखाश्च जम्बुशाखाश्च वीर्यवान् चकार लक्ष्मणश्चित्वा सीतायाः सुखमासनम् तत्र श्रियमिव अचिन्त्यां रामः दाशरथिः प्रियाम् ईषत् सलज्जमानां ताम् अध्यारोपयतल्प्लवं पार्श्वे तत्र च वैदेह्याः वसने भूषणानि च प्लवे कठिनकाजं च रामश्चक्रे समाहितः
आरोप्य सीतां प्रथमं सङ्गाटं परिगृह्य तौ ततः प्रेतरतुः यत्तौ प्रीतौ दशरथात्मजौ कालिन्दीं मध्यम् आयाताः सीता ये तु येनाम् अवन्दथ स्वस्ति देवी तरामि त्वां पारयेत् मे पतिव्रतं यच्चे त्वां गोसहस्रेण सुराघटशतेन च स्वस्ति प्रत्यागते रामे पुरीम् इक्ष्वाकुपालितां कालिन्दीमत सीता तु याचमाना कृत अञ्जलिः तीरमेव अभिसम्प्राप्ता दक्षिणं वरवर्णिनी ततः प्लवेन अंशुमतीं शीघ्रगामूर्मिमालिनीं तीरजैः बहुभिः वृक्षैः सन्तेरुः यमुनां नदीं ते तीर्णाः प्लवमुत्सृज्य प्रस्थाय यमुनावनात् श्यामं न्यग्रोधमासेदुः शीतलं हरितच्छदं न्यग्रोधं समुपागम्य वैदेही च अभ्यवन्दत नमस्ते अस्तु महावृक्ष पारयेत् मे पतिव्रतं कौसल्यां चैव पश्येम सुमित्रां च यशस्विनीम् इति सीता अञ्जलिं कृत्वा पर्यगच्छत् मनस्विनी अवलोक्य ततः सीताम् आयाचन्तीम् अनिन्दितां दयितं च विधेयां च रामः लक्ष्मणम् अब्रवीत् सीतामादाय गच्छ त्वम् अग्रतः भरतनुज पृष्ठतो अनुगमिष्यामि स आयुधः द्विपदाम्बर यद्यत् फलं प्रार्थयते पुष्पं वा जनकात्मजा तत्तत् प्रयच्छ वैदेह्या यत्र अस्याः रमते मनः एकं पादपं गुल्मं लतां वा पुष्पशालिनीम् अदृष्टरूपां पश्यन्ति रामं पप्रच्छ स अबला रमणीयान् बहुविधान् पादपान् कुसुमोत्करान् सीतावचनसम्रब्धः आनयामास लक्ष्मणः विचित्रवालुकजलां हंससारसनादितां रेमे जनकराज्यस्य सुता प्रेक्ष्य तदा नदीं कोशमात्रं ततो गत्वा भ्रातरौ रामलक्ष्मणौ बहून् मेद्यान् मृगान् हत्वा चेरतुः यमुनावने कृत्यते बर्हिणपूगनादिते शुभे वने वानरायुते समं नदी वप्रम् उपेत्य सत्वरं निवासम् आजग्मुः अदीनदर्शनाः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 55 सर्गः सीतारामाभ्यां नमः 55 सर्गः अथ रात्र्यां व्यतीतायाम् अवसुप्तम् अनन्तरं प्रबोधयामास शनैः लक्ष्मणं रघुपुङ्गवः सौमित्रे शृण्वन्यानां बल्गुव्याहरतां स्वनं सम्प्रतिष्ठामहे कालः प्रस्थानस्य परन्तप प्रसुप्तस्तु ततो भ्रात्रा समये प्रतिबोधितः जहो निद्रां च तन्द्रां च प्रसक्तं च परिश्रमं तत उत्थाय ते सर्वे स्पृष्ट्वा नद्या शिवं जलं पन्थानं ऋषिभिः जुष्टं चित्रकूटस्य तं ययुः ततः सम्प्रस्थितः काले रामः सौमित्रिणा सह सीतां कमलपत्राक्षीम् इदं वचनमब्रवीत् आदीप्तानिव वैदेही सर्वतः पुष्पितान् नगान् स्वैः पुष्पैः किंशुकान् पश्य मालिनः शिशिर अत्यये पश्य बल्लातकान् बिल्वान् नरैः अनुपसेवितान् फलपुष्पैः अवनान्तान् नूनं शक्ष्याम जीवितुम् पश्य द्रोणप्रमाणानि लम्बमानानि लक्ष्मण मधूनि मधुकारीभिः सम्भृतानि नगे नगे एष क्रोशति नत्यूहः तं शिखी प्रतिकूजति रमणीये वनो देशे पुष्पसंस्तरसङ्कटे मातङ्गयूथानुसृतं पक्षिसङ्ग अनुनादिनं चित्रकूटम् इमं पश्य प्रवृद्धशिखरं गिरिं समभूमितले रम्ये धूमैः बहुभिः आवृते पुण्ये रंस्यामहे तात चित्रकूटस्य कानने ततस्तौ पादचारेण गच्छन्तौ सह सीतया रम्यम् आसेदतुः शैलं चित्रकूटं मनोरमं तं तु पर्वतमासाद्य नानापक्षिगणायुतं बहुमूलफलं रम्यं सम्पन्न सरस उदकं मनोज्ञः अयं गिरिः सौम्य नानाद्रुमलतायुतः बहुमूलफलः रम्यः आजीवः
प्रतिभाति मे मुनयश्च महात्मानः वसन्ति अस्मिन् शिलोच्छये अयं वासः भवेत् तात वयमत्र वसेमहि इति सीता च रामश्च लक्ष्मणश्च कृत अंजलिः अभिगम्य आश्रमं सर्वे वाल्मीकिम् अभिवादयन् तान् महर्षिः प्रमुदितः पूजयामास धर्मवित् आस्यतामिति च उवाच स्वागतं ते तं निवेद्य च ततो अब्रवीत् महाबाहुः लक्ष्मणं लक्ष्मण अग्रजः सन्निवेद्य यथा न्यायम् आत्मानं ऋषये प्रभुः लक्ष्मण आनयदारूणि दृढानि च वराणि च कुरुष्व आवसतं सौम्य वासे मे अभिरतं मनः तस्य तद्वचनं श्रुत्वा सौमित्रिः विविधान् द्रुमान् आजहार ततश्चक्रे पर्णशालामरिन्दम तां निश्चितां बद्धकठां दृष्ट्वा रामः सुदर्शनां शुश्रूषमाणम् एकाग्रम् इदं वचनमब्रवीत् येणः अयं मांसमाहृत्य शालामिच्छामहे वयं कर्तव्यं शमनं सौमित्रे चिरजीविभिः मृगं हत्वा आनय क्षिप्रं लक्ष्मण इह शुभेच्छन कर्तव्यः शास्त्रदृष्टः हि विधि धर्मम् अनुस्मर भ्रातुः वचनमाज्ञाय लक्ष्मणः परवीरः चकार च यथोक्तं हि तं रामः पुनरब्रवीत् ऐनेयं श्रपयस्व एतत् शालां गच्छामहे वयं त्वर सौम्य मुहूर्तो अयं ध्रुवश्च दिवसो हि अयं स लक्ष्मणः कृष्णमृगं हत्वा मेद्यं प्रतापवान् अतः चिक्षेप सौमित्रिः समिद्धे जातवेदसी तत्तु पक्वं समाज्ञाय निश्चितं चिन्नशोणितं लक्ष्मणः पुरुषव्याघ्रम् अथ राघवम् अब्रवीत् अयं सर्वः समस्ताङ्गः श्रुतः कृष्णमृगः यमया देवता देवसङ्काश यजस्व कुशलो हि असि रामः स्नात्वा तु नियतः गुणवान् जपकोविदः सङ्ग्रहेण अकरोत् सर्वान् मन्त्रान् सत्र आवसानिकान् इष्ट्वा देवगणान् सर्वान् विवेश अवसत शुचिः बभूव च मनोह्लादः रामस्य अमिततेजसः वैश्वेदेव बलिं कृत्वा रौद्रं वैष्णवमेव च वास्तु संशमनीयानि मङ्गलानि प्रवर्तयन् जपं च न्यायतः कृत्वा स्नात्वा नद्यां यथाविधि पापसंशमनं रामः चकार बलिमुत्तमं वेदिस्थलविधानानि चैत्यानि आयतनानि च आश्रमस्य अनुरूपाणि स्थापयामास राघवः तां वृक्षपर्णच्छदनां मनोज्ञां यथा प्रदेशं सुकृतां निवातां वासाय सर्वे विविशुः समेताः सभां यथा देवगणाः सुधर्मां सुरम्याम् आसाद्य तु चित्रकूटं नदीं च तां माल्यवतीं सुतीर्थां ननन्दहृष्टः मृगपक्षिजुष्टां जहो च दुःखं पुरविप्रवासात् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 56 सर्गः सीतारामाभ्यां नमः 57 सर्गः कथयित्वा तु दुःखार्थः सुमन्त्रेण चिरं सः रामे दक्षिणकूलस्थे जगाम स्वगृहं गुहः भरद्वाज अभिगमनं प्रयागे च सभाजनम् गिरेः गमनं तेषां तत्रस्थैः अभिलक्षितम् अनुज्ञातः सुमन्त्रः तो योजयित्वा हयोत्तमान् अयोध्यामेव नगरी प्राययौ गूढदुर्मनाः सवनानि सुगन्धीनि सरितश्च सरांसि च पश्यन् यत्तः ययौ शीघ्रं ग्रामाणि नगराणि च ततः सायाह्नसमये द्वितीये अकनिसारथिः अयोध्यां सम् अनुप्राप्य निरानन्दां ददर्शः सशून्यामिव निशब्दां दृष्ट्वा परमदुर्मनाः सुमन्त्रः चिन्तयामास शोकवेगसमाहतः कच्चित् न स गजा स अश्वाः स जनाधिपा रामसन्तापदुःखेन दग्धा शोकाग्निना पुरी इति चिन्तापरः सूतः वाजिभिः शीघ्रयायिभिः नगरद्वारमासाद्य त्वरितः प्रविवेशः सुमन्त्रम् अभिधावन्तः शतशः सहस्रशः क्व राम इति पृच्छन्तः सूतम् अभ्यद्रवन्नराः तेषां शशंस गङ्गायाम् अहम् आपृच्छ्य राघवम् अनुज्ञातः निवृत्तो अस्मि
धार्मिकेण महात्मना ते तीर्णा इति विज्ञाय बाष्पूर्णमुखानराः अहो दिग्गिति निश्वस्य हा राम इति विचिक्रुषुः शुश्रावच वचस्तेषां वृन्दं वृन्दं च तिष्ठितां हताः स्म खलु ये न इह पश्याम इति राघवं दानयज्ञविवाहेषु समाजेषु महत्सु च न द्रक्ष्यामः पुनर्जातु धार्मिकं रामम् अन्तरा किं समर्थं जनस्यास्य किं प्रियं किं सुखावहम् इति रामेण नगरं पित्रेव परिपालितं वातायनगतानां च स्त्रीणाम् अन्तर आपणं राममेव अभितप्तानां शुश्राव परिदेवनं स गज राजमार्गमध्येन सुमन्त्रः पिहिताननः यत्र राजा दशरथः तदेव उपाययौ गृहं सः अवतीर्य रथाश्चीघ्रं राजवेश्म प्रविश्य च कक्ष्याः सप्तभिः चक्राम महाजनसमाकुलाः हर्मैः विमानैः प्रासादैः अवेक्ष्य अथ समागतं हाहाकारकृता नार्यः राम अदर्शनकर्षिताः आयतैः विमलैः नेत्रैः अश्रुवेगपरिप्लुतैः अन्योन्यम् वीक्षन्ते अव्यक्तम् आर्ततराः स्त्रियः ततो दशरथस्त्रीणां प्रासादेभ्यः ततस्ततः रामशोकाभितप्तानां मन्दं शुश्रावजल्पितं सह रामेण निर्यातः विना रामम् इह आगतः सूत किं नाम कौसल्यां क्रोशन्तीं प्रत्यक्षति यथाच मन्ये दर्जीवम् एवं नु सुकरं ध्रुवम् यथा च मन्ये दुर्जीवम् एवं न सुकरं ध्रुवम् अच्छिद्य पुत्रे निर्याते कौसल्या यत्र जीवति सत्यरूपं तु तद्वाक्यं राजस्त्रीणां निशामयन् प्रदीप्तैव शोकेन विवेश सहसा गृहं स प्रविश्य अष्टमीं कक्ष्यां राजानं दीनमातुरं पुत्रशोकपरिद्यूरम् अपश्यत् पाण्डुरे गृहे अभिगम्य तमासीनं राजानम् अभिवाद्य च सुमन्त्रः रामवचनं यथोक्तं प्रत्यवेदयत् स तूष्णीमेव तच्छ्रुत्वा राजा विद्रुतमानसः मूर्छितः न्यपतद्भूमौ रामशोक अभिपीडितः ततो अन्तःपुरम् आविद्धं मूर्छिते पृथ्वीपतौ उत्सृत्य बाहु चुक्रोश नृपतौ पतितेक्षितौ सुमित्रया तु सहिता कौसल्या पतितं पतिम् उत्थापयामास तदा वचनं च इदमब्रवीत् इमं तस्य महाभागदूतं दुष्करकारिणः वनवासात् अनुप्राप्तं कस्मात् न प्रतिभाषसे अद्य इमम् अनयं कृत्वा व्यपत्रपसि राघव उत्तिष्ठ सुकृतं ते अस्तु शोकेन स्यात् सहायता देव यस्याः भयात् रामं न अनुपृच्छसि सारथिं न इह तिष्ठति कैकेयी विश्रब्दं प्रतिभाष्यतां सा तथा उक्त्वा महाराजं कौसल्या शोकलालसा धरण्यां निपपात आशु बाष्प विप्लित भाषिणी विलपन्तीं तदा दृष्ट्वा कौसल्यां पतितां भुवि पतिं च अवेक्ष्यताः सर्वाः सवन्तातृरुदुः स्त्रियः ततस्तमन्तःपुरनादम् उत्थितं समीच वृद्धाः तरुणाश्च मानवाः स्त्रियश्च सर्वाः रुरुदुः समन्ततः पुरं तदा आसीत् पुनरेव संकुलम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 57 सर्गः सीतारामाभ्यां नमः 58 सर्गः प्रत्याश्वस्तः यदा राजा मोहात् प्रत्यागतस्मृतिः तदा आजुहाव तं सूतं रामवृत्तान्तकारणात् तदा सूतः महाराजं कृत अंजलिः उपस्थितः राममेव अनुशोचन्तं दुःखशोकसमन्वितं वृद्धं परमसन्तप्तं नवग्रहमिव द्विपं विनिश्वसन्तं ध्यायन्तम् अस्वस्थम् इव कुञ्जरम् राजा तु रजसा सूतं ध्वस्त अंगं स्वं समुपस्थितम् अश्रुपूर्णमुखं दीनम् उवाच परमार्थवित् क्व नु वत्स्यति धर्मात्मा वृक्षमूल उपाश्रितः स अत्यन्त सुखितः सूत किम् अशिष्यति राघवः दुःखस्य अनुचितः दुःखं सुमन्त्र शयनोचितः भूमिपाल आत्मजः भूमौ शेते कथम् अनाथवत् यं यान्तम् अनुयान्ति स्म पदाति रथकुञ्जराः स वत्स्यति कथं रामः विजनं वनमाश्रितः व्यालैर्मृगैः आचरितं कृष्णसर्पनिषेवितं कथं कुमारो वैदेह्या सार्धं वनमुपाश्रितौ सुकुमार्या तपस्विन्या सुमन्त्र सह सीतया राजपुत्रो कथं पादैः अवरुह्य
गतौ सिद्धार्थः खलु सूत त्वं येन दृष्टौ मम आत्मजौ वनान्तं प्रविशन्तौ तौ अश्विनौ इव मन्दरं किम् उवाच वचो रामः किम् उवाच च लक्ष्मणः सुमन्त्रवनमासाद्य किम् उवाच च मैथिली आसितं शयितं भुक्तं सूत रामस्य कीर्तय जीविष्यामि इयम् एतेन ययातिः इव साधुषु इति सूतः नरेन्द्रेण चोदितः सज्जमानया उवाच वाचा राजानं स बाष्पपरिबद्धया अब्रवीत् मे महाराज धर्ममेव अनुपालयन् अञ्जलिं राघवः कृत्वा शिरसा विप्रणम्य च सूत मद्वजनाथस्य तातस्य विदितात्मनः शिरसा वन्दनीयस्य वन्द्यौ पादौ महात्मनः सर्वमन्तःपुरं वाच्यं सूत मद्वचनात् त्वया आरोग्यम् अविशेषेण यथार्हम् अभिवादनं माता च मम कौसल्या कुशलं च अभिवादनम् अप्रमादं च वक्तव्या ब्रूयाश्च येनाम् इदं वचः धर्मनित्या यथा कालम् अग्नि आगारपरा भव देवी देवस्य पादौ च देववत् परिपालय अभिमानं च मानं च त्यक्त्वा वर्तस्व मातृषु अनुराजानम् आर्यां च कैकेयीम् अम्बकारय कुमारः भरते वृत्तिः वर्तितव्या च राजवत् अपि अज्येष्ठा हि राजानः राजधर्ममनुस्मर भरतः कुशलं वाच्यः मद्वचनेन च सर्वासु एव यथा न्यायं वृत्तिं वर्तस्व मातृषु वक्तव्यश्च महाबाहुः इक्ष्वाकुकुलनन्दनः पितरं यौवराज्यस्थः राज्यस्थम् अनुपालय अतिक्रान्तवया राजा मां स्म येनं व्यपरोरुदः कुमारराज्ये जीवस्व तस्य एव आज्ञा प्रवर्तनात् अब्रवीचापि मां भूयः भृशम् अश्रूणि वर्तयन् माथेव मम माता ते द्रष्टव्या पुत्रगर्दिनी इत्येवं मां महाबाहुः ब्रुवन्येव महायशाः रामः राजीवपत्राक्षः भृशम् अश्रूणि अवर्तयत् लक्ष्मणस्तु सुसंक्रुद्धः निःश्वसन् वाक्यमब्रवीत् केन अयम् अपराधेन राजपुत्रः विवासितः राज्ञा तु खलु कैकेय्या लघु च आश्रित्य शासनम् कृतं कार्यम् अकार्यं वा वयं येन अभिपीडिताः यदि प्रव्राजितः रामः लोभकारणकारितं वरदाननिमित्तं वा सर्वदा दुष्कृतं कृतम् इदं तावत् यथा कामम् ईश्वरस्य कृते कृतं रामस्य तु परित्यागे न हेतुम् उपलक्ष्ये असमीक्ष्य समारब्धं विरुद्धं बुद्धिलाघवात् जनिष्यति सक्रोश राघवस्य विवासनम् अहं तावत् महाराजे पितृत्वं न उपलक्ष्ये भ्राता भर्ता च बन्धुश्च पिता च मम राघवः सर्वलोकप्रियं त्यक्त्वा सर्वलोकहिते रतं सर्वलोक अनुरज्येत कथं च अनेन कर्मणा सर्वप्रजा अभिरामं हि रामं प्रव्रज्य धार्मिकं सर्वलोकविरोधेन कथं राजा भविष्यति जानकी तु महाराज निःश्वसन्ति तपस्विनी भूत अपगत चित्ता इव विष्टिता विस्मृता स्थिता अदृष्टपूर्वव्यसना राजपुत्री यशस्विनी तेन दुःखेन रुदति नैव मां किञ्चिदब्रवीत् उदीक्षमाणा भर्तारं मुखेन परिशुष्यता मुमोच सहसा बाष्पं प्रयान्तम् उपवीक्ष्य सा तथैव रामः अश्रुमुखः कृताञ्जलिः स्थितः अब्रवीत् लक्ष्मण बाहुपालितः तथैव सीता रुदति तपस्विनी निरीक्षते राजरथं तथैव माम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 58 सर्गः सीतारामाभ्यां नमः 59तमः सर्गः मम तु अश्वाः निवृत्तस्य न प्रावर्तन्त वर्त्मनि उष्णम् अश्रु विमुञ्चन्तः रामे सम्प्रस्थिते वनम् उभाभ्यां राजपुत्राभ्याम् अथ कृत्वा अहमञ्जलिं प्रस्थितः रथमास्ताय तद्दुःखम् अभिधारयन् गुहेन सार्धं तत्रैव स्थितो अस्मि दिवसान् बहून् आशया यदि मां रामः पुनः शब्दापयेतिथि विषये ते महाराज महाव्यसनकर्षिताः अपि वृक्षाः परिम्लानाः स पुष्प अङ्कुरकोरकाः उपतप्त उदकाः नद्यः पल्वलानि सरांसि च परिशुष्कपलाशानि वनानि उपवनानि च
न च सर्पन्ति सत्त्वानि व्यालः न प्रचरन्ति च रामशोकाभिभूतं निष्कूजम् अभवत्वनं लीनपुष्करपत्राश्च नद्यश्च कलुषोदकाः सन्तप्तपद्माः पद्मिन्यः लीनमीनविहङ्गमाः जलजानि च पुष्पाणि माल्यानि स्थलजानि च न अतिभान्ति अल्पगन्धीनि फलानि च यथा पुरम् अत्र उद्यानानि शून्यानि प्रलीनविहगानि च न च अभिरामान् आरामान् पश्यन्ति मनुजर्षभ प्रविशन्तम् अयोध्यायां न कश्चित् अभिनन्दति नरा रामम् अपश्यन्तः निश्वसन्ति मुहुर्मुहुः देवराजरतं दृष्ट्वा विना राममिहागतं दूरात् अश्रुमुखः सर्वाः राजमार्गे गतो जनः हर्मैः विमानैः प्रासादैः अवेक्ष्य रथम् आगतं हाहाकारकृताः नार्यः रामदर्शनकर्षिताः आयतैः विमलैः नेत्रैः अश्रुवेगपरिप्लुतैः अन्योन्यम् अभिवीक्षन्ते अव्यक्तम् आर्ततरा स्त्रियः न मित्राणाम् उदासीनजनस्य च अहम् आर्ततया कञ्चित् विशेषं न उपलक्ष्ये अपृष्टमनुष्याः च नागतुरङ्गमा आर्तस्वरपरिम्लानाः निश्वसन्ति निश्वसितनिस्वना निरानन्दाः महाराज रामप्रव्राजन आतुरा कौसल्यापुत्रहीना इव अयोध्या प्रतिभाति वे सूतस्य वचनं श्रुत्वा वाचा परमदीनया बाष्प उपहतया सूतम् इदं वचनमब्रवीत् कैकेय्या विनियुक्तेन पाप अभिजन भावया मया न मन्त्रकुशलैः वृद्धैः सह समर्थितं न सुहृद्भिः न च अमात्यैः मन्त्रयित्वा स नैगमैः मया अयम् अर्थः सम्मोहात् स्त्रीहेतोः सहसा कृतः भवितव्यतया नूनम् इदं वा व्यसनं महत् कुलस्य अस्य विनाशाय प्राप्तं सूत यदृच्छया सूत यदि अस्ति ते किञ्चित् मयापि सुकृतं कृतं त्वं प्रापय आशु मां रामं प्राणा संत्वरयन्ति मां यद्यद्यापि ममैव आज्ञा निर्वर्तयतु राघवं न चक्ष्यामि विना रामं मुहूर्तमपि जीवितुम् अथवापि महाबाहुः गतः दूरं भविष्यति मामेव रथमारोप्य शीघ्रं रामाय दर्शय दंष्टः महेश्वासः क्व असौ लक्ष्मणपूर्वजः यदि जीवामि साधु येनं पश्येयं सीतया सह लोहिताक्षं महाबाहुम् आमुक्तमणिकुण्डलं रामं यदि न पश्येयं गमिष्यामि यमक्षयम् अतो नु किं दुःखतरं यो अहम् इक्ष्वाकुनन्दनम् इमाम् अवस्थाम् आपन्नः न इह पश्यामि राघवं हा राम रामानुज हा वैदेही तपस्विनी न मां जानीत दुःखेन म्रियमाणम् अनाथवत् स तेन राजा दुःखेन वृषम् अर्पितचेतनः अवगाढः सुदुष्पारं शोकसागरमब्रवीत् रामशोकमहावेगः सीताविरहपारगः श्वसित ऊर्मि महावर्तः बाष्पवेग जलाविलः बाहुविक्षेपं मीनः असौ विक्रन्दित महास्वनः प्रकीर्णकेशशैवालः कैकेयी बडवामुखः मम अश्रुवेगप्रभवः कुब्जवाक्य महाग्रहः वरवेला नृशंसायाः रामप्रव्राजन आयतः यस्मिन् वन निमग्नो अहं कौसल्ये राघवं विना दुस्तरः जीविता देवी मया अयं शोकसागरः अशोभनं यो अहमिह अद्य राघवं दिदृक्षमाणः न लभे स लक्ष्मणम् इतीव राजा विलपन् महायशाः पपाततूर्णं शयने च मूर्छितः इति विलपति पार्थिवे प्रनष्टे करुणतरं द्विगुणं च रामहेतोः वचनम् अनुनिशम्य तस्य देवी भयम् अगमत् पुनरेव राममाता इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 19 सर्गः सीतारामाभ्यां नमः। 6 सर्गः
ततो भूत उपसृष्टा इव वेपमाना पुनः पुनः धरण्यां गतसत्त्वा इव कौसल्या सूतमब्रवीत् नयमां यत्र काकुत्स्थः सीता यत्र च लक्ष्मणः तान् विना क्षणमपि अद्य जीवितुं न उत्सहे हि अहं निवर्तय रथं शीघ्रं दण्डकान्नय मामपि अथ तानानुगच्छामि गमिष्यामि यमक्षयं बाष्पवेग उपगतया च वाचा सज्जमानया इदम् आश्वासयन् देवीं सूतः प्राञ्जलिरब्रवीत् त्यज शोकं च मोहं च सम्भ्रमं दुःखजं तथा व्यवधूय च सन्तापं वने वत्स्यति राघवः लक्ष्मणश्चापि रामस्य पादौ परिचरन् वने आराधयति धर्मज्ञः परलोकं जितेन्द्रियः विजने अपि वने सीता वासं प्राप्य गृहेषु इव विस्रम्भं लभते अभीता रामे विन्यस्तमानसा न अस्या दैन्यं कृतं किञ्चित् स सूक्ष्मम् अपि लक्ष्यते उचित इव प्रवासानां वैदेही प्रतिभाति मे नगर उपवनं गत्वा यथा स्म रमते पुरा तथैव रमते सीता निर्जनेषु वनेषु अपि बाला इव रमते सीता बालचन्द्रनिबाणना रामा रामे हि अधीनात्मा विजने अपि वने सति तद्गतं हृदयं यस्याः तद् अधीनं च जीवितम् अयोध्या हि भवेत् अस्या रामहीना तथा वनं परिपृच्छति वैदेही ग्रामाश्च नगराणि च गतिं दृष्ट्वा नदीनां च पादपान् विविधानपि रामं वा लक्ष्मणं वापि दृष्ट्वा जानाति जानकी अयोध्या क्रोशमात्रे तो विकारम् इव सा आश्रिता इदमेव स्मरामि अस्याः सहसा एव उपजल्पितं कैकेयी संश्रितं जल्पं न इदानीं प्रतिभाति मा ध्वंसयित्वा तु तद्वाक्यं प्रमादात् पर्युपस्थितं ह्लादनं वचनं सूतः देव्या मधुरमब्रवीत् अध्वना वातवेगेन सम्भ्रमेण आतपेन च न विगच्छति वैदेह्याः चन्द्रांशु सदृशी प्रभा सदृशं शतपत्रस्य पूर्णचन्द्र उपमप्रभं वदनं तद्वदान्यायाः वैदेह्याः न विकम्पते अलक्तरसरक्ता भावलक्तरसवर्जितौ अद्यापि चरणौ तस्याः पद्मकोशसमप्रभौ अलक्तरसरक्ता अभाव लक्त रसवर्जितौ अद्यापि चरणौ तस्याः पद्मकोशसमप्रभौ नूपुर उत्कृष्टलीला इव केलं गच्छति भामिनी इदानीमपि वैदेही रागान्यस्तभूषणा गजं वा वीक्ष्य सिंहं वा व्याघ्रं वा वनमाश्रिता न आहारयति संत्रासं बाहु रामस्य संशिता न शोचाः ते न च आत्मा ते शोचः नापि जनाधिपः इदं हि चरितं लोके प्रतिष्ठास्यति शाश्वतं विदूय शोकं प्रहृष्टमानसा महर्षिया ते पति सुव्यवस्थिताः वने रताः वन्यफलाशनाः पितुः शुभां प्रतिज्ञां प्रतिपालयन्ति ते तथापि सूतेन सुयुक्तवादिना निवार्यमाणा सुतशोककर्षिता न चैव देवी विररामकूजितात् प्रियेति पुत्रेति च राघवेति च इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे षष्ठीतमः सर्गः सीतारामाभ्यां नमः।